अम्मे नारायणा देवी नारायणा लक्ष्मी नारायणा भद्रे नारायणा अम्मे नारायणा देवी नारायणा लक्ष्मी नारायणा भद्रे नारायणा। देवी नारायणीयं दशकं 11 ब्रह्मनारद संवादम्। श्रीनारदः पद्मजमेकदाः पितस्त्वया सृष्टमिदं जगत् किं विष्णुना वा गिरिशेन वा किम् अकर्तृकं वा सकलेश्वरः कः इति ऋतोजःसुतमहासाधु पृष्टं त्वया नारद मां शृणुत्वं विभाति देवी खलु सर्वशक्तिस्वरूपिणी सा भुवनस्य हेतुः एकं परं ब्रह्म सदद्वितीयम् आत्मेति वेदान्तवचोभिरुक्ता न सा पुमां स्त्री च न निर्गुणा सा स्त्रीत्वं च पुंस्त्वं च गुणैर्दधाति सर्वं तदा वास्यमितं जगत् सा जाता न सर्वं तत एव जातं तत्रैव सर्वं च भवेत् प्रलीनं सैवाखिलं नास्ति च किञ्चिनान्यत् गौणानि चान्तःकरणेन्द्रियाणि सा निर्गुणा वाङ्मतिगोचरा च सा स्तोत्रमन्त्रैः सगुणा महद्भिः संस्तूयते भक्तविपन्निहन्त्री सुधासमुद्रे वसतीयमार्या द्वीपे विचित्राद्भुतशक्तियुक्ता सर्वं जगद्यद्वशगं वयं च त्रिमूर्तयो नाम यदाश्रिता स्मः तद्दत्तशक्तित्रयमात्रभाजः त्रिमूर्तयः पुत्रवयं विनीताः तदाज्ञया साधु सदापि कुर्मः ब्रह्माण्डसर्गस्थितिसंहृतिश्च दैवेन मूढं कविमातनोति सा दुर्बलं तु प्रबलं करोति पंगुं गिरिं लङ्घयते च मूकं कृपावती च तनुते सुवाचम् यत्किञ्चिदज्ञायि मया महत्त्वं देव्यास्तदुक्तं तव सङ्ग्रहेण सर्वत्र तद्वर्णय विस्तरेण विधत्स्वभक्तिं हृदये जनानाम् इति ऋतोजेन मुनिः प्रसन्नः तव प्रभावं करुणार्द्रचित्ते व्यासं तथान्यांश्च यथोचितं स प्रबोधयामास पवित्रवाग्भिः न मे गुरुस्त्वच्चरितस्य वक्ता न मे मतिस्त्वत्स्मरणेकसक्ता अवाच्यवक्ताहमकार्यकर्ता नमामि मातश्चरणाम्बुजं ते नमो देवि दुर्गे शिवे भीमनादे सदा सरस्वत्यरुन्धत्ययोगस्वरूपे विभूतिश्चचिकालरात्रिसती त्वं नमस्ते जगत्तारिणि त्राहि दुर्गे सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते। जय आदिपराशक्ति की जय।